आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परमपूज्यान् स्वकीयान् विद्यागुरून् प्रणम्य द्वितीयसत्रे शब्दरत्नसहितायाः प्रौढमनोरमायाः पाठः आरभ्यते। सिद्धान्तकौमुद्यां नतिस्रिचतस्री इति सूत्रस्य अर्थनिरूपणावसरे भट्टोजिदीक्षितेन प्रियाः त्रयः यस्याः सा प्रियत्री इत्यत्र तिस्रादेशवारणाय स्त्रियाम् इति त्रिचतुरोः विशेषणं नाङ्गस्य इत्युक्तम्। तस्य कौमुदी ग्रन्थस्य अयम् आशयः त्रिचतुरोः स्त्रियां तिस्रिचतस्री इति सूत्रं वर्तते। अस्मिन् सूत्रे स्त्रियाम् इति पदमस्ति। तत् पदं कस्य विशेषणं? त्रिचतुरोः इत्यस्य विशेषणम् अथवा अङ्गस्य विशेषणम्? वदन्तु इति प्रश्नः वर्तते। यदि अङ्गस्य विशेषणं भवति तथा सति स्त्रीत्वे अर्थे विद्यमानं यत् त्रिचतुररूपम् अङ्गं तस्य स्थाने तिस्रिचतस्री आदेशौ भवतः इति सूत्रार्थः स्यात्। यदा त्रिचतुरोः इत्यत्र स्त्रियाम् इति विशेषणं स्यात् तदा वाच्यवाचकभावसम्बन्धेन स्त्रियां विद्यमानयोः त्रिचतुरोः क्रमेण तिस्रिचतस्री इत्येतौ आदेशौ स्यातां विभक्तौ इति सूत्रस्य अर्थः स्यात्। अत्र स्त्रियाम् इति कस्य विशेषणमस्ति इति विचारः। तदा प्रौढमनोरमायां दीक्षितैः उच्यते यत् स्त्रियाम् इति त्रिचतुरोः इत्यस्यैव विशेषणं वर्तते न अङ्गस्य। कुतः? तर्हि एका परिभाषा वर्तते श्रुतानुमितयोः श्रुतसम्बन्धः बलीयान्। त्रिचतुरोः स्त्रियां तिस्रिचतस्री इत्यस्मिन् सूत्रे त्रिचतुरोः इति पदं श्रुतं वर्तते। अङ्गस्य इत्यस्य अत्र अधिकारः आयाति। अतः श्रुतानुमितयोः श्रुतसम्बन्धः बलीयान् अस्यां परिभाषायाम् अनुमितशब्दः अधिकारपरः एवञ्च यस्य अधिकारः भवति एवञ्च यः शब्दः साक्षात् सूत्रे एव पठितः श्रुतः वर्तते तत्र सूत्रे पठितेन शब्देन सह यः सम्बन्धः सः सम्बन्धः एव बलवान् भवति अन्तरङ्गत्वात्। यतोहि त्रिचतुरोः स्त्रियां तिस्रिचतस्री इति सूत्रे स्त्रियां त्रिचतुरोः इत्युभयोः शब्दयोः पाठः वर्तते। उभयोः शब्दयोः पाठेन यदा पदार्थयोः अन्वयः अपेक्षितः भवति तदानीं पदस्य श्रुतत्वात् पदेन
पदार्थोपस्थितिः शीघ्रं भवति। अतः शीघ्रोपस्थितिनिमित्तकत्वेन श्रुतपदाभ्यां प्रतिपाद्यस्य अर्थस्य अन्वयः संबंधः अंतरंगः। अनुमित पदार्थेन साकं यदा श्रुत पदार्थस्य संबंधः अपेक्षते तदा सः संबंधः बहिरंगः। यतो हि त्रिचतुरोः स्त्रियां तिस्रि चतस्रि इति सूत्रे अंगस्य इति पदं न श्रुतं वर्तते। अंगस्य इति अधिकार लभ्यं भविष्यति। अतः अधिकार करणे कश्चन कालः अपेक्षते। तद यदा अधिकारः भविष्यति तदा अंगस्य इत्यनेन पदेन अर्थस्य उपस्थितिः, उपस्थितार्थस्य च स्त्रियाम् इति पदेन प्रतिपाद्यस्य अर्थस्य अन्वयः इति कृत्वा अधिकारार्थेन साकं अधिकृतं यत्पदं तदर्थेन साकं श्रुत पदार्थस्य संबंधः बहिरंगः भवति। श्रुत पदार्थेन साकं श्रुत पदार्थस्य संबंधः अंतरंगः भवति। अतः अंतरंगत्वात् स्त्रियाम् इति त्रिचतुरोः एव विशेषणं न तु अंगस्य। तस्य फलं किं वर्तते? फलमस्ति प्रियाः त्रयः यस्याः सा प्रियत्री। अत्र अन्य पदार्थः स्त्री वर्तते। एवंच अन्य पदार्थे स्त्रियां समुदायस्य वृत्तित्वेन तद्घटक त्रिशब्दस्य अवृत्तित्वात् स्त्रियाम् अर्थे विद्यमानः अयं त्रिशब्दः न वर्तते, अपितु प्रियत्री इति बहुव्रीहि संज्ञकः शब्द एव अन्य पदार्थे विद्यमानः अस्ति। तद्घटकस्य त्रिशब्दस्य स्त्रियां विद्यमानत्वाभावेन त्रिचतुरोः स्त्रियां तिस्रि चतस्रि इति सूत्रेण तिस्रादेशो न भवति। तेन प्रियत्रिशब्दस्य मतिशब्दवत् रूपम् इति तस्य फलं वर्तते। पठन्तु। त्रिचतुरो विशेषणादिति श्रुतत्वाद्धि त्रिचतुरोः इति इत्यस्यैव स्त्रियाम् इति विशेषणं नाङ्गस्य इति भावः। नाङ्गस्य इति भावः। अस्य शब्दरत्न ग्रन्थे नाङ्गस्य इति अंगस्य अश्रुतत्वात् इति लिखितं वर्तते। अंगस्य अश्रुतत्वात् तथा च श्रुतानुमितयोः श्रुतसम्बन्धः बलीयान्। विशेष्य विशेषण भावस्थले यत्र विशेष्यता गृह्यते सा विशेष्यता यत्किंचित् विशेषणता निरूपितैव भवति। तर्हि विशेष्यता यदि विशेषणता निरूपिता जायते तदनन्तरं विशेष्यतायाः विशेषणताकांक्षा न भवति, आकांक्षा न जायते। अत्र अंगस्य इत्यस्यापि अधिकारः वर्तते। त्रिचतुरोः इत्यस्य साक्षात् सूत्रे पाठः वर्तते। स्त्रियाम् इत्यस्य यदि त्रिचतुरोः इत्यत्र विशेषणतया अन्वयः जातः चेत् स्त्रियां विशेषणता आगता, त्रिचतुरोः विशेष्यता आगता। तर्हि त्रिचतुर शब्द निष्ठा या विशेष्यता सा स्त्री अर्थनिष्ठ विशेषणता निरूपिता जाता। पुनः विशेष्यतायाः विशेषणताकांक्षा नोदेति, तस्मात् तस्यां विशेष्यतायां विशेषणान्तरस्य अंगस्य न अन्वयः। अतः अंगस्य स्त्रियाम् इति विशेषणानन्तरमपि अंगस्य
त्रिचतुरोः इत्यत्र अन्वयः न भवति। एवं खलु? अतः कथंचिदपि त्रिचतुरोः अंगस्य न अन्वयः, अपितु त्रिचतुरोः इति अभेदेन अंग इत्यत्र अन्वयः। विभक्ति विपरिणामं कृत्वा, अर्थात त्रिरूपं यदंगम चतुररूपं यदंगम तस्य स्थाने तिस्रादेशः। तस्मात् अत्र तिस्रादेशः न भवति। स्त्रियां विद्यमानस्य त्रिशब्दस्य स्थाने तिस्रादेशः, स्त्रियां विद्यमानस्य चतुर्शब्दस्य स्थाने चतस्रादेशः विभक्तौ परतः इत्यर्थः लभ्यते इति शब्दरत्नकाराणाम् आशयः। अत्र प्रियत्रि शब्दे तिस्रादेशः कुतो न भवति इत्याकांक्षायां कैश्चित् एवं व्याख्यायते। प्रियत्रि शब्दे बहुव्रीहि समासः वर्तते, तथा च बहुव्रीहि समासः अन्य पदार्थ प्रधानकः भवति। अनेकमन्य पदार्थे इति सूत्रेण अन्य पदार्थे विद्यमानानां सुबन्तानां समास विधानात् बहुव्रीहि समासः अन्य पदार्थ प्रधानः भवति। अन्य पदार्थ अत्र स्त्री वर्तते, एवंच स्त्रियाः अन्य पदार्थत्वेन बहुव्रीहि रूपम् अंगम तत्र स्त्रीत्वे अर्थे वर्तते, न तु तदवयव त्रिशब्दः। अतः अत्र त्रिशब्दस्य स्थाने तिस्रादेशः न भवति इति कैश्चित् एवं व्याख्यानं कृतं वर्तते। तत्र भट्टोजिदीक्षितैः उच्यते यत् अत्रेदं वक्तव्यम् इति ग्रन्थेन भट्टोजिदीक्षितैः समासे द्विविधा वृत्तिर्भवति, जहत्स्वार्था वृत्ति अजहत्स्वार्था वृत्ति। प्रियाः त्रयः यस्याः इति लौकिक विग्रहे प्रियत्रिशब्दे बहुव्रीहि समासः, तथा च बहुव्रीहि समासेपि द्वे वृत्ति स्तः, जहत्स्वार्था वृत्ति अजहत्स्वार्था वृत्ति। जहत्स्वार्था वृत्ति इत्यस्य कः अर्थः? जहति पदानि स्वार्थं यस्यां वृत्तौ सा जहत्स्वार्था वृत्ति। अर्थात जहत्स्वार्था वृत्ति पक्षे समास घटक पदानां अर्थः न भवति, समास घटक पदम अनर्थकं भवति। प्रियत्रि शब्दे यदि जहत्स्वार्था वृत्तिः अंगीक्रियते तथा सति अत्र समास घटक त्रिशब्दस्य अर्थः नास्ति, त्रिशब्दः अनर्थकः। किन्तु यदा अजहत्स्वार्था वृत्तिः अंगीक्रियते, अजहत्स्वार्थ इत्यस्य न जहति पदानि स्वार्थं यस्यां वृत्तौ सा अजहत्स्वार्था वृत्ति। अजहत्स्वार्था वृत्ति पक्षे समास घटक पदानामपि अर्थः भवति, अतः अजहत्स्वार्था वृत्ति पक्षे समास घटकं पदम अर्थवत् भवति इति कृत्वा प्रियत्रिशब्द घटक त्रिशब्दः स्त्रियां वर्तत एव। तर्हि यदा स्त्रीत्वे अर्थे विद्यमानस्य त्रिशब्दस्य तिस्रादेशः भवति विभक्तौ परतः इति अर्थः क्रियते, तदा प्रियत्रिशब्दे अजहत्स्वार्था वृत्ति स्वीकार पक्षे प्रियत्रिशब्द घटक त्रिशब्दस्य स्त्रीत्वे अर्थे वृत्तिः शक्तिः वर्तते एव। यतोहि अजहत्स्वार्था वृत्ति पक्षे समुदाय शक्तिः अपि अंगीक्रियते, तर्हि प्रियत्रि शब्दस्यापि स्त्रीत्वे रूपे अर्थे शक्तिः वर्तते अन्य पदार्थे। अवयवानामपि
शक्तिः अंगीकरणीया। तर्हि प्रिय शब्दस्यापि अन्य पदार्थे शक्तिः अंगीकरणीया, त्रि शब्दस्यापि अन्य पदार्थे शक्तिः अंगीकरणीया। अन्यथा जह अजहत स्वार्थावृत्ति पक्षे यदि अवयव शक्तिः न अंगीक्रियेत तथा सति अजहत स्वार्था वृत्तिरेव न स्यात्। यदि समुदाय शक्तिः नांगीक्रियेत तर्हि वैयाकरणानां सिद्धान्तः भज्येत। यतोहि वैयाकरणैः समासे विशिष्टे समुदाये शक्तिः अंगीक्रियते पंकज शब्दवत्। समासे खलु भिन्नैव शक्तिः पंकज शब्दवत्। बहूनां वृत्तिधर्माणां वचनैरेव साधने स्यान् महद्गौरवं तस्मात् एकार्थी भाव आश्रितः इति भट्टोजि दीक्षितैः कारिकायाम् उक्तं वर्तते। अतः दीक्षितानां नये अजहत स्वार्थावृत्ति पक्षे प्रिय शब्दस्यापि अन्य पदार्थ प्रतिपादकत्वं वर्तते, त्रि शब्दस्यापि अन्य पदार्थ प्रतिपादकत्वम् अस्ति, एवञ्च प्रियत्रि इति समुदायस्यापि अन्य पदार्थ प्रतिपादकत्वं वर्तते। तर्हि त्रि शब्दः अत्र अन्य पदार्थः कः? स्त्री रूपः अर्थः अन्य पदार्थः। स्त्री रूपे अर्थे वृत्ति घटकस्य त्रि शब्दस्यापि वृत्तिः शक्तिः अंगीक्रियते। तथा च वाच्यवाचक भाव संबंधेन समास घटक त्रि शब्दः स्त्रियां वर्तत एव। तदानीं त्रि शब्दस्य स्थाने तिस्रादेशः स्यादेव। एवञ्च यैः कैश्चित् एवं व्याख्यानं कृतं यत् स्त्रियः अन्य पदार्थत्वेन बहुव्रीहि रूप अंगस्यैव वाच्यवाचक भाव संबंधेन शक्तिः वर्तते, न तु तद्घटकस्य त्रि शब्दस्य तद्व्याख्यानम् अपव्याख्यानं वर्तते, तद्व्याख्यानम् उचितं नास्ति। एवं खलु अत्र अजहत स्वार्था वृत्तिपक्षे तु त्रि शब्दस्यापि अर्थवत्वं वर्तत एव। तु शब्दस्य प्रयोगः अस्ति खलु, तस्य कः आशयः इति शब्दरत्नकारैः वक्ष्यते यत् तुना सोक्तार्थे अरुचिर सूचिता। सोक्तार्थे इत्यस्य भैरवमिश्रैः, भैरवी टीका अस्ति खलु, सोक्तार्थे इत्यस्य भैरवमिश्रैः अर्थः कृतः अत्रेदम् इति वाक्येन प्रतिपाद्ये अर्थे। अत्रेदम् इति वाक्येन प्रतिपाद्ये अर्थे अरुचिः सूचिता। का अरुचिः वर्तते? तर्हि प्रियत्रि शब्दे जहत स्वार्था द्वे वृत्ति स्तः इति दीक्षितैः उक्तं खलु। जहत स्वार्था वृत्ति अत्रेदं वक्तव्यं जहत स्वार्था वृत्ति पक्षे प्रियत्रि शब्द घटक त्रि शब्दः अनर्थकः इति अत्रेदम् इति वाक्य संदर्भेन अयम् अर्थः दीक्षितैः उक्तः। सः अर्थः अरुचिग्रस्तः वर्तते। कुतः? तु द्वितीय वाक्ये तुना अयम् अर्थः भेद्यते। अत्र अरुचिबीजं किं? तर्हि शब्दरत्नकारैः उच्यते अत्रारुचिबीजं जहत स्वार्था तु तत्रैव रूढिर्यत्र विरोधिनी। सर्वत्र वृत्तित्वावच्छेदेन जहत स्वार्थ वृत्त्योः ग्रहणं न वर्तते, अपितु जहत स्वार्था वृत्ति कुत्र अंगीक्रियते? जहत स्वार्था तु तत्रैव रूढिर्यत्र विरोधिनी। यत्र रूढ्यर्थेन साकम् अव्यवार्थस्य विरोधः भवति तत्रैव समासे जहत स्वार्था वृत्तिः अंगीक्रियते। रूढ्यर्थः इत्युक्ते समुदायार्थः। यत्र समुदायार्थस्य अव्यवार्थेन साकं विरोधः तादृश समासे एव जहत स्वार्था वृत्तिः अंगीक्रियते। यथा अश्वगंधा, रथंतर, पंकज इत्यादि शब्दे तत्र मंडप, अश्वगंधा मंडपादि शब्दे जहत स्वार्था वृत्तिः अंगीक्रियते। कथम अंगीक्रियते? मंडप शब्दस्य
यदि उच्चैः वदतु। मण्डपशब्दस्य अव्यवार्थः वर्तते मण्डकर्मकपानकर्ता। मण्डं पिबति इति मण्डपः। मण्ड ज्ञायते? हाँ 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 इत्युक्ते हाँ हाँ अस्तु अस्तु अस्तु। तर्हि मण्डं पिबति इति मण्डपः। तर्हि अव्यवार्थः कः वर्तते? मण्डकर्मक पानकर्ता एवं खलु। किन्तु मण्डप शब्दस्य समुदायार्थः वर्तते यज्ञादेः कृते गृहविशेषः एव मण्डप शब्देन उच्यते। विवाहादि संस्कारार्थं गृहादिविशेषस्य निर्माणं भवति खलु, तत् मण्डप इति उच्यते। यज्ञमण्डप, विवाहमण्डप इति उच्यते। तर्हि अत्र अव्यवार्थस्य समुदायार्थेन साकं विरोधात् मण्डप शब्दे जहत्स्वार्था वृत्तिः अंगीक्रियते। अत्र प्रियत्रिशब्दे तु अव्यवार्थस्य समुदायार्थेन साकं विरोधः न वर्तते इति कृत्वा अत्र जहत्स्वार्था वृत्तिपक्षः अंगीकर्तुं न शक्यते इति स्वयमेव दीक्षितः तु शब्दस्य प्रयोगं कृत्वा अमुम् अर्थं बोधयितुम् इच्छति। एवं खलु। कुतः अत्र अव्यवार्थः कः वर्तते? प्रियत्रि शब्दे प्रियाः त्रयः यस्याः सा प्रियत्री। अर्थात त्रित्व विशिष्ट प्रिय संबंधी अयमर्थः। अव्यवार्थः कः अस्ति? त्रित्व विशिष्ट प्रिय संबंधी। समुदायार्थः कः वर्तते? त्रित्व विशिष्ट प्रिय संबंधिनी स्त्री। तर्हि तस्यां स्त्रियां त्रित्व विशिष्ट प्रिय संबंधः अस्ति न वा? तर्हि अव्यवार्थः अपि वर्तते त्रित्व विशिष्ट प्रिय संबंधी, समुदायार्थः अपि वर्तते त्रित्व विशिष्ट प्रिय संबंधी। तत्र तथा च अत्र अव्यवार्थस्य समुदायार्थेन साकं विरोधः नास्ति। अतः प्रियत्रिशब्दे जहत्स्वार्था वृत्तिः अंगीकर्तुं न शक्यते। तस्मात् अत्र अजहत्स्वार्था वृत्तिरेव अभिमता अस्ति इति भट्टोजि दीक्षितः तु शब्देन उच्यते। तर्हि जहत्स्वार्था वृत्तिपक्षे तु त्रिशब्दोपि स्त्रियां वर्तत एव। तथा च यैः कश्चित् प्रियत्रिशब्दे तिस्रादेशवारणाय पूर्वोक्तं व्याख्यानं कृतं, तेन व्याख्यानेनापि अत्र तिस्रादेशः प्राप्नोत्येव। तस्मात् तद्व्याख्यानस्य फलं किमपि न वर्तते इति दीक्षितैः उच्यते। तदनन्तरम् अत्रेदं वक्तव्यम् इति एतत् सर्वं प्रतिपाद्य यदा सोक्तार्थेव स्वस्य संतोषो न भवति तदा ग्रंथकारः सिद्धान्तभूतम् अर्थं वक्तुं पुनः यतते। अत्र भट्टोजि दीक्षितैः किमुक्तं? प्रियत्रिशब्दे जहत्स्वार्था वृत्तिः अंगीकर्तुं शक्यते, अजहत्स्वार्था वृत्तिः अपि अंगीकर्तुं शक्यते। पूर्वं जहत्स्वार्था वृत्तिपक्षे तु त्रिशब्दः अनर्थकः इति उक्तवान्। पुनश्च अत्र जहत्स्वार्था वृत्तिपक्षः न अंगीकर्तुं शक्यते रूढ्यर्थेन साकम् अविरोधात् इति मनसि निधाय द्वितीयवाक्ये तु शब्दस्य प्रयोगः कृतः। तेन तुना अत्र पूर्वोक्तार्थे अरुचिः सूचिता। एवं खलु। किन्तु तस्मात् अजहत्स्वार्था वृत्तिपक्षः एव अंगीकरणीयः इति आगतं खलु। यदा अजहत्स्वार्था वृत्तिपक्षः प्रियत्रिशब्दे अंगीक्रियते तदा सोक्तार्थेन साकं विरोधः दीक्षितस्य। यतोहि अजहत्स्वार्था वृत्तेः व्यपेक्षारूप सामर्थ्ये पर्यवसानम्। अजहत्स्वार्थायाः वृत्तेः
व्यपेक्षा रूपे अर्थे पर्यवसानम। समर्थः पदविधि इति सूत्र भाष्ये भाष्यकारैः उक्तेषु अनेकेषु अर्थेषु व्यपेक्षा रूप सामर्थ्यम एकार्थी भाव रूप सामर्थ्यं च इति अयमपि पक्षः उक्तः वर्तते। तत्र वाक्ये व्यपेक्षा रूप सामर्थ्यम, वृत्तौ एकार्थी भाव रूपं सामर्थ्यम। व्यपेक्षा नाम का? तर्हि स्वार्थ पर्यवसायिनां शब्दानां आकांक्षादिवसात् यः परस्पर संबंधः सा व्यपेक्षा। तर्हि व्यपेक्षा इत्युक्ते व्यपेक्षा इत्युक्ते न, व्यपेक्षा इत्युक्ते संबंधः। स्वार्थ पर्यवसायिनां पदानां आकांक्षादिवसात् यः परस्पर संबंधः सा व्यपेक्षा। तर्हि व्यपेक्षा इत्युक्ते संबंधः। तर्हि व्यपेक्षा रूपं सामर्थ्यं वाक्ये भवति। वाक्ये वाक्य घटकानां पदानां अर्थवत्वं भवति न वा? भवति खलु। तर्हि वाक्ये पदं स्वार्थं न जहाति। राज्ञः पुरुषः इति वाक्यं वर्तते। अस्मिन् वाक्ये एकार्थी भाव रूपं सामर्थ्यं नास्ति, अपितु व्यपेक्षा रूपं सामर्थ्यं वर्तते। कुतः? स्वार्थ पर्यवसायिनां पदानां राजपुरुषादि पदानां आकांक्षादिवसात् राजा पुरुषम् आकांक्षते, पुरुषः राजानम् आकांक्षते इति उभयोः परस्पर साकांक्षितत्वं वर्तते। तर्हि स्वार्थ पर्यवसायिनां, स्वार्थे उभयोः पदयोः पर्यवसानम् अस्ति न वा? अस्ति। तर्हि स्वार्थ पर्यवसायिनोः पदयोः आकांक्षादिवसात् यः परस्पर स्वस्वामी भावादि रूपः संबंधः, स संबंध एव व्यपेक्षापदेन उच्यते। तस्मात् राज्ञः पुरुषः इति वाक्ये व्यपेक्षा रूपं सामर्थ्यं वर्तते। व्यपेक्षा रूपे सामर्थ्ये राज्ञः पुरुषः इति वाक्य घटकं पदं स्वार्थं जहाति न जहाति? जहाति। पदं स्वार्थस्य परित्यागं न करोति। तर्हि अजहत् स्वार्थ पक्षस्य कः अभिप्रायः? न पदानि न जहति स्वार्थं यस्यां वृत्तौ, सा अजहत् स्वार्था वृत्ति। तत्र वृत्ति न वर्तते इत्युक्ते राज्ञः पुरुषः इति वाक्यस्य समास संज्ञा नास्ति, किन्तु साम्यं वर्तते। अजहत् स्वार्था वृत्ति पक्षे समास घटकानि पदान्यपि स्वार्थं न जहति, वाक्येपि वाक्य घटकानि पदानि स्वार्थं न जहति इति कृत्वा अत्र अजहत् स्वार्था वृत्ति पक्षस्य व्यपेक्षा रूपे सामर्थ्ये पर्यवसानं भवति। अवगतवान्? किन्तु दीक्षितैस्तु समासे विशिष्टे शक्तिः साधिता वर्तते। समासे खलु भिन्नैव शक्तिः पंकज शब्दवत् बहूनां वृत्तिधर्माणां वचनैरेव साधने स्यात् महद्गौरवं तस्मात् एकार्थी भाव आश्रितः। तर्हि वृत्तित्वावच्छेदेन वृत्तिपदं समासपदं वृत्तिमात्रोपलक्षणम् इति तस्य व्याख्यानं कौण्डभट्टेन भूषणसारग्रन्थे कृतं वर्तते। तर्हि समासपदं वृत्तिमात्रोपलक्षणम्, अतः वृत्तित्वावच्छेदेन एकार्थी भाव रूपं सामर्थ्यं स्वीकृतं वर्तते। एकार्थी भाव रूपं सामर्थ्यम् इत्युक्ते समुदाय शक्तिः अंगीकृता वर्तते। अत्र यदि अजहत् स्वार्था वृत्ति अंगीक्रियेत, तथा सति अजहत् स्वार्था वृत्ति पक्षे प्रिय शब्दस्यापि अर्थवत्वमस्ति, त्रि शब्दस्यापि अर्थवत्वं वर्तते। तथा च क्लिप्त अवयव शक्त्यैव बोध निर्वाह संभवे समुदाय शक्तिः न स्यात्। समुदाय शक्ति कल्पने किमपि प्रमाणं न वर्तते। अवयवे अवयवस्य या क्लिप्ता निश्चिता शक्तिः वर्तते, तया क्लिप्त शक्त्यैव
त्रित्व विशिष्ट प्रिय संबंधी इति बोध संभवे समुदाय शक्ति न सिद्धा स्यात्। तथा च समासत्वावच्छेदेन समासे या शक्ति अभिप्रेता वर्तते प्रतिज्ञाता वर्तते तस्याः प्रतिज्ञायाः अत्र भंगापत्ति स्यात् इति सोक्तार्थे एव अस्वारस्यं मनसि निधाय अत्रेदं वक्तव्यम् इत्यनेन दीक्षितैः व्याख्यान्तरम् आरभते। अत्रेदं तत्त्वमस्ति वक्तव्यं वा? हा? अत्रेदं तत्त्वम् न भो अग्रे अग्रे अत्र तु प्रियत्रि शब्दे अजहत् स्वार्था वृत्तिः अस्ति इति प्रतिपाद्य तदनन्तरम् अत्रेदं तत्त्वं तत्त्वम् इत्युक्ते एतावत् पर्यन्तं मया तत्त्वं न उक्तम् आसीत् इदानीं तत्त्वम् उच्यते। एतावत् पर्यन्तं कुतः न तत्त्वम् उक्तम् आसीत्? यदि प्रियत्रि शब्दे अजहत् स्वार्था वृत्तिः स्वीकृता स्यात् तर्हि कारिकायां यः अर्थः उक्तः मया कारिकायां यः अर्थः प्रतिज्ञातः तेन प्रतिज्ञातेन अर्थेन साकम् अत्र विरोधः स्यात्। यतोहि तत्र तु कारिकायां समासशक्ति निर्णये समासे विशिष्टे शक्तिः प्रतिज्ञाता वर्तते। समासे विशिष्टे शक्ति साधनायैव तस्य प्रकरणस्य आरम्भः अस्ति। यदि समासे शक्तिः विशिष्टे शक्तिः न स्यात् तथा सति अत्र अवयवे एव शक्तिः स्यात् तथा सति अत्र गौरवं स्यात्। यदि तत्र प्रतिज्ञया साकं विरोधवारणाय दीक्षितः एवं कल्पयेत् अवयवानामपि शक्तिः स्वीक्रियते समुदायस्यापि शक्तिः स्वीक्रियते इति एवं वदेत् तदा अवयवानामपि शक्तिः कल्पनीया समुदायस्यापि शक्तिः कल्पनीया। यदि एवं उच्यते तर्हि त्रयाणां शक्ततावच्छेदकत्वं कल्पनीयम्। यस्य पदस्य शक्तिः उच्यते तत् पदं शक्तं भवति। पदं शक्तं तर्हि अत्र प्रिय त्रि इति पदं वर्तते। प्रिय शब्दस्यापि स्त्रियां शक्तिः स्वीक्रियते त्रि शब्दस्यापि स्त्रियां शक्तिः स्वीक्रियते प्रियत्रि इति समाससंज्ञकस्य शब्दस्यापि शक्तिः स्वीक्रियते चेत् शक्ततावच्छेदकं प्रियत्वं त्रित्वं प्रियत्रित्वं च इति त्रितयस्य शक्ततावच्छेदकत्वं कल्पनीयम् इति दीक्षितस्य सोक्तार्थे एव गौरवं स्यात्। एवं खलु? तस्मात् दीक्षितस्य आशयः एवं वर्णयितुम् अशक्यः यत् अजहत्स्वार्था वृत्तिपक्षे अवयवानां समुदायस्य च शक्तिः अन्यपदार्थे कल्प्यते इति वर्णयितुं न शक्यते। अन्यथा त्रितयस्य शक्यतावच्छेदक स्वीकार प्रयुक्त रूपं गौरवम् आपद्येत। तस्मात् एतत् सर्वं मनसि निधाय दीक्षितैः अत्रेदं तत्त्वम् इति ग्रन्थेन प्रियत्रि शब्दे यत् तत्त्वं वर्तते तत्त्वम् इत्युक्ते तत्त्वम् इत्युक्ते न ज्ञायते। कोशः वर्तते तत्त्वं वस्तुनि याथार्थे तत्त्वं वस्तुनि याथार्थे तत्त्वम् इत्यस्य अर्थः याथार्थ्यम्। अत्र वास्तविकः अर्थः कः वर्तते इति इदानीं मया प्रतिपाद्यते। तर्हि अत्रेदं तत्त्वं तत्त्वम् इत्युक्ते याथार्थ्यम्। अत्र वास्तविकः अर्थः कः अस्ति इति इदानीं मया उच्यते। एवं खलु? तर्हि अत्र तत्त्वं किमस्ति? तर्हि जहत्स्वार्था वृत्तिरेव अत्रापि अभिप्रेता। अत्रेदं तत्त्वम् अर्थात् प्रियत्रि शब्दे जहत्स्वार्था वृत्तिरेव अभिप्रेता वर्तते। यदा जहत्स्वार्था वृत्तिपक्षः स्वीक्रियते तथा सति अवयवानाम् अर्थः अस्मिन् पक्षे नास्ति तर्हि अवयवानाम् आनर्थक्यम्। एवञ्च समुदाये शक्तिः
स्वीकरणीया जहत्स्वार्थावृत्ति पक्षे तथा च प्रतिज्ञातेन अर्थेन साकं विरोधोऽपि न भवति। किन्तु अस्मिन् पक्षे एकः क्लेशः पतितः कैश्चित्पु इत्यनेन कृतस्य व्याख्यानस्य भट्टोजिदीक्षितैः यत् खण्डनं कृतं तत् खण्डनं न युज्यते। तस्मात् भट्टोजिदीक्षितैः इदानीम् उच्यते स्त्रियाम् इत्यस्य अङ्गम् स्त्रियाम् इति अङ्गविशेषणम् इति सम्यगेव। मया यत् खण्डनं पूर्वं कृतं वस्तुतः तत् खण्डनं न सम्भवति, अपितु स्त्रियाम् इत्यस्य अङ्गविशेषणत्वमपि सम्यगेव वर्तते। तथा च स्त्रियाम् अर्थे विद्यमानं यदङ्गम् तद्रूपस्य त्रिशब्दस्य स्थाने तिस्रादेशः स्यात् विभक्तौ परतः। एवञ्च प्रियत्रिशब्दे इदानीं त्रिशब्दस्य स्थाने तिस्रादेशः न प्राप्नोति इति भट्टोजिदीक्षितैः उच्यते। एकवारं ग्रन्थसन्दर्भं पठन्तु। प्रियत्रिरिति हा। अत्र व्याचक्षते स्त्रिया अन्यपदार्थत्वेन बहुव्रीहि रूपम् अङ्गं तत्र वर्तते। त्रिशब्दस्तु पुंनपुंसकयोरेवेति तिस्रादेशो नेत्यादि। तर्हि अत्र त्रिशब्दः कुत्र उपलभ्यते? पुंनपुंसकयोरेव। तर्हि यदा पुंसि अर्थे विद्यमानः त्रिशब्दः भवति, नपुंसक अर्थे विद्यमानः त्रिशब्दः भवति, तदा तस्य स्थाने तिस्रादेशः न भवति। एवं खलु? यदा पुंसि अर्थे नपुंसक अर्थे वा त्रिशब्दः विद्यमानः भवति तदा तस्य स्थाने तिस्रादेशः न भवति। कदा भवति? यदा स्त्रियाम् अर्थे विद्यमानः त्रिशब्दः भवति तदा एव त्रिचतुरोः स्त्रियां तिस्त्रिचतस्री इति सूत्रेण तिस्रादेशः भवति। अत्र तु प्रियत्रिघटक त्रिशब्दः स्त्रियाम् अर्थे विद्यमानः न वर्तते, अपितु अंगम बहुव्रीहि रूपम अंगम स्त्रियाम् अर्थे विद्यमानं वर्तते। तद घटक त्रिशब्दः स्त्रियाम् अर्थे विद्यमानः न वर्तते इति कृत्वा तस्य स्थानेन तिस्रादेशः इति कैश्चित् एवं व्याख्यानं कृतम्। अत्रेदं वक्तव्यम् जगत्स्वार्थायां त्रिशब्दो अनर्थकः, अजहत्स्वार्थायां तु स्त्रियां वर्तत एव। तत् कथं पुंनपुंसकवृत्तिता संगच्छताम्। तर्हि उच्यते अजहत् कैश्चित् किमुक्तं यत् बहुव्रीहि रूपम् अंगमेव स्त्रियां वर्तते, तद घटक त्रिशब्दः प्रियशब्दो वा स्त्रियां न वर्तते। अतः त्रिशब्दः पुंनपुंसकयोरेव भवति, स्त्रियां वृत्तिघटक त्रिशब्दः स्त्रियां न भवति इति कैश्चित् उक्तम्। अजहत् स्वार्थावृत्ति पक्षे तु प्रियत्रिशब्द घटक त्रिशब्दस्यापि स्त्रियाम् अर्थे वृत्तिः वर्तते। तर्हि वृत्तिघटक त्रिशब्दः पुंनपुंसकयोरेव एवकारेण स्त्रियाम् इत्यर्थस्य व्यावृत्तिः कृता, कैश्चित् सा व्यावृत्तिः न संगच्छते। यतो हि अजहत् स्वार्थावृत्ति पक्षे प्रियत्रिघटक त्रिशब्दोपि स्त्रियां वर्तत एव। तत् कथं त्रिशब्दस्य पुंनपुंसकयोः एव वृत्तिता इति संगच्छताम्। पुंनपुंसकयोरेव वृत्तिता न संगच्छते इति उक्तम्। तर्हि एतावता ग्रन्थसन्दर्भेन प्रियत्रिशब्दे का वृत्तिः भट्टोजिदीक्षितैः अंगीकृता? अजहत् स्वार्था वृत्तिः अंगीकृता। किन्तु तथा स्वीकारे स्वोक्तार्थेन साकं विरोधः। यतो हि समासे खलु भिन्नैव शक्तिः पंकज शब्दवत् इति कारिकया यः अर्थः प्रतिज्ञातः तेन प्रतिज्ञातेन साकम् अत्र विरोधः। पुनश्च गौरवमपि वर्तते। तृतयस्य शक्ततावच्छेदक स्वीकारेण अत्र गौरवमपि अस्ति इति सर्वं मनसि निधाय अत्रेदं तत्त्वम् इत्यनेन अत्र यत्
याथार्थ्यं वर्तते तत् याथार्थ्यं प्रतिपादयितुं अग्रे व्याख्यानं करोति दीक्षितः। अत्रेदं सत्यं, किन्तु त्रिशब्दस्तु अनर्थकः। तर्हि कैश्चित् किमुक्तं यत् प्रियत्रिशब्दे स्त्रिया एव अन्यपदार्थत्वेन बहुव्रीहिरूपम् अङ्गमेव स्त्रियाम् अर्थे विद्यमानम् अस्ति, न तु त्रिशब्दः। अयं कैश्चित् उक्तः अर्थः सर्वथा नोपयुज्यते, सर्वथा उचितः नास्ति। यतोहि अयम् अर्थः केवलं जहत्स्वार्थावृत्तिपक्षे एव योजयितुं शक्यते, अजहत्स्वार्थावृत्तिपक्षे योजयितुं न शक्यते। अत्र प्रियत्रिशब्दे अजहत्स्वार्थावृत्ति यदि स्वीक्रियेत तथा सति तद्घटक त्रिशब्दो शब्दस्यापि स्त्रियां वृत्तिता अस्त्येव। एवं न जहत्स्वार्थावृत्तिपक्षे अवयव अजादिभिः स्त्रीत्वस्य विशेषणान् नेह पंचाजी इति अजाद्यतष्टाप् इति सूत्रस्य व्याख्यानावसरे दीक्षितैः उक्तं खलु। अत्र समाहारनिष्ठं स्त्रीत्वं न तु अवयवनिष्ठं। तर्हि यत्र समुदायस्य स्त्रियां वृत्तिता भवति तत्र अवयवस्य स्त्रियां वृत्तिता नाङ्गीक्रियते। पंचानाम् अजानां समाहारः पंचाजी, तत्र टाप् कुतो न भवति? यतोहि समुदायनिष्ठं स्त्रीत्वं वर्तते, न तु अजनिष्ठं स्त्रीत्वम्। अज तु समुदायस्य एकदेशावयवः वर्तते। तर्हि यत्र समुदायस्य स्त्रीत्वे रूपे अर्थे वृत्तिता अङ्गीक्रियते तत्र जहत्स्वार्थावृत्तिपक्षे अवयवस्य वृत्तिता नाङ्गीक्रियते। अतएव पंचाजी इत्यादौ नटा। अवगतं? तद्वत् अत्र त्रिशब्दस्य स्त्रियां वाच्यवाचक भाव संबंधेन वृत्तिता न वर्तते। त्रित्वनिष्ठं कदाचिदपि स्त्रीत्वं न भवति, अपितु अत्र त्रिशब्दस्य वाच्यवाचक भाव, त्रिशब्दस्य स्त्रियां शक्तिः नास्ति इत्यर्थः। तर्हि त्रिशब्दः स्त्रियां न वर्तते, केन संबंधेन? वाच्यवाचक भाव संबंधेन न वर्तते, अपितु प्रियत्रि इति बहुव्रीहि रूपम् अंगमेव वाच्यवाचक भाव संबंधेन स्त्रियां वर्तते इति कैश्चित्तु इत्यस्य आशयः। स आशयः सर्वथा न उचितः इति भट्टोजी दीक्षितः प्रतिपादयितुम् इच्छति। तर्हि तस्य उचितत्वाभावे किं प्रयोजकम् इति भट्टोजी दीक्षितः वदति। प्रियत्रि इत्यत्र समासः वर्तते, तत्र भवदुक्तः अर्थः जहत्स्वार्थायां वृत्तिपक्षे एव स्वीकर्तुं शक्यते, अजहत्स्वार्थायां वृत्तिपक्षे तु भवदुक्तः अर्थः न स्वीकर्तुं शक्यते। अजहत्स्वार्थायां वृत्तिपक्षे तु त्रिशब्दोऽपि स्त्रियां वर्तत एव इति भट्टोजी दीक्षितस्य वाक्यम्। अजहत्स्वार्थायां वृत्तिपक्षे तु, ग्रन्थः नास्ति भवतां पार्श्वे, ग्रन्थं पश्यन्तु। अजहत्स्वार्थायां वृत्तिपक्षे तु त्रिशब्दोऽपि स्त्रियां वर्तत एव। एवं खलु? तर्हि अत्र भवद्भिः किमुच्यते? प्रियत्रिशब्दघटकत्रिशब्दः वाच्यवाचकभावसम्बन्धेन स्त्रियां न वर्तते, किन्तु अजहत्स्वार्थायां वृत्तिपक्षे तु प्रियत्रि इति बहुव्रीहिसमासघटकत्रिशब्दस्यापि वाच्यवाचकभावसम्बन्धेन स्त्रियां वृत्तिता वर्तते एव। भवतां कः आशयः? त्रिशब्दस्य पुंनपुंसकयोरेव वृत्तिता, न तु स्त्रियां वृत्तिता। इदानीं स्त्रियामपि वृत्तिता आगता एव, तथा च पुंनपुंसकयोरेव वृत्तिता इति कथं संगच्छतां? न संगच्छते इति भट्टोजी दीक्षितस्य आशयः।
स्थानयोः तु स्त्रीत्ववाचकत्वं नास्ति। तदा बहुव्रीहि कथं स्यात्? नाम बहुव्रीहि समुदायस्य नाम इदानीं शक्यतावच्छेदकत्वं तत् अवच्छेदकत्रयं स्वीकृतं खलु। एवं प्रियत्वं, त्रित्वं, समुदायत्वं प्रियत्रित्वं हा तर्हि प्रियत्रित्वम् इत्यत्र स्त्रीत्ववाचकत्वं भवति। हा प्रियत्वं, त्रित्वं प्रियशब्दस्य त्रिशब्दस्य अन्यपदार्थवाचकत्वं न वर्तते इति भवतामाशय। तथा सति बहुव्रीहि समासः न प्राप्नोति। बहुव्रीहि समास विधायकं सूत्रं किम्? अनेकमन्य पदार्थ अन्य पदार्थे विद्यमानम् अनेकं सुबन्तं सुबन्तेन सह समस्यते। तर्हि अन्य पदार्थे समस्यमान पदयोः अन्य पदार्थे वृत्तिताङ्गीकरणीया खलु। अत्र समस्यमान पदं वर्तते प्रियपदं त्रिपदं तस्य अन्य पदार्थे यदि शक्तिः न अङ्गीक्रियते अजहत् स्वार्थावृत्ति पक्षे तदा बहुव्रीहि समास एव न प्राप्नोति। अतः अजहत् स्वार्थावृत्ति पक्षे अवयवानाम् अथ च समुदायस्य अन्य पदार्थ प्रतिपादकत्वं स्वीकरणीयं तदा एव बहुव्रीहि समासः भवितुम् अर्हति इति भैरवमिश्रैः भैरवी टीकाय अयं पूर्वपक्षः। किं न इदानीं भट्टोजि दीक्षितः तस्य ग्रन्थस्य खण्डनाय अत्रेदं वक्तव्यम् इत्यनेन व्याख्यानं कृतं। व्याख्यानानन्तरं स्वस्य व्याख्यानेन स्वस्यैव सन्तुष्टिः न जाता। स्वस्य व्याख्यानेन स्वस्यैव भवान् किमपि तादृशम् एकं कार्यं करोति येन कार्येन भवतामेव सन्तुष्टिः न जायते तदनन्तरं तत्सर्वं कार्यं नष्टं कृत्वा पुनः अन्येन प्रकारेण तत्कार्यं भवान् आरभते न वा कदाचित् एवं भवति न वा भवति। तर्हि तद् कैश्चित् एवं अत्र एवं व्याचक्षते इत्यनेन कैश्चित् यः अर्थः प्रतिपादितः तस्य खण्डनाय भट्टोजि दीक्षितेन अत्रेदं वक्तव्यम् इत्यनेन व्याख्यानम् आरब्धं। किन्तु सर्वस्मिन्नपि व्याख्याने भट्टोजि दीक्षितस्य अरुचिः आगता। अरुचेः बीजं तु मया उक्तं नावगतम्। एतादृशं किञ्चित् स्वीकर्तुं शक्नुमः नाम तत्र स्त्रीत्ववाचकत्वम् अस्ति। पूर्वं किम् अत्रेदं वक्तव्यम् एतदनन्तरम् अत्र जहत् स्वार्थावृत्तिपक्षे त्रिशब्दः अनर्थकः इति उक्तं खलु। अत्र भट्टोजि दीक्षितस्य अरुचिः वर्तते इति स्वयमेव भट्टोजि दीक्षितः अग्रिमवाक्यघटक तु शब्देन बोधितवान्। तु अस्ति खलु अजहत् स्वार्थावृत्तिपक्षे तु शब्देन अत्रेदं वक्तव्यम् इति वाक्य संदर्भेन प्रतिपादिते अर्थे अरुचिः सूचिता। तर्हि तत्रापि अस्वारस्यम् आगतं खलु। अजहत् स्वार्थावृत्तिपक्षे तु त्रिशब्दोपि स्त्रियां वर्तते एव इत्यर्थेपि अरुचिः वर्तते। एतादृशार्थस्वीकारे इदानीं कारिकया प्रतिपाद्येन अर्थेन साकं विरोधः इति संपूर्णे व्याख्यानेपि अस्वारस्यम् आगतं। तस्मात् अत्रेदं तत्त्वम् इत्यनेन अत्र वस्तुतः यत् तत्त्वं वर्तते तत् तत्त्वं प्रतिपादयितुम् इदानीं व्याख्यानम् आरभ्यते। अत्रेदं तत्त्वं जहत्स्वार्थैव वृत्ते जहत्स्वार्थैव वृत्तिर् इह अभिमता लक्ष्यानुरोधा। अत्र जहत्स्वार्थ एव वृत्तिः अंगीकृता वर्तते। तथा सति सोक्तार्थेन कारिकया प्रतिपाद्येन अर्थेन साकम् इदानीं विरोधः न वर्तते। किन्तु क्लेशः कः आगतः? अत्र व्याचक्षते इत्यनेन यः अर्थः उक्तः तस्य अर्थस्य खण्डनं भवितुं न अर्हति। यतोहि तैः आदौ किमुक्तं यत् प्रियत्रीति बहुव्रीहि रूपं यदङ्गं वर्तते तस्यैव स्त्रियां वृत्तिता अस्ति न तु तद्घटक त्रिशब्दस्य। इदानीं सः अर्थः सिद्ध्यति। जहत् स्वार्थावृत्तिपक्षे अवयवानाम् अर्थवत्वं न वर्तते अपितु समुदायस्यैव अर्थवत्वं।
तथा प्रियत्री शब्दस्यैव स्त्रियां वृत्तिता वर्तते तर्हि तदा अंगविशेषणत्वेपि न दोषः इति स्त्रियां यदंगम इति सम्यगेव इति भट्टोजी दीक्षितः वदति। तेन अङ्गं स्त्रियामिति सम्यगेव। तेन स्त्रियाम् अंगम अंगम स्त्रियाम् इत्यस्य अर्थः स्त्रियाम् अंगम इति यद् व्याख्यानं कृतं तद् व्याख्यानम् उचितमेव सम्यगेव वर्तते। अत्र स्त्रियां इत्यस्य अङ्गेन सह अन्वयः भवति। अन्वयः क्रियते तदपि सम्यगेव अस्ति। स्त्रीशब्दस्य पुंनपुंसकवाचितातो तदा भूतपूर्वगत्या तदा जो है तदा जहत्स्वार्था वृत्ति पक्षे इदानीं त्रिशब्दस्य पुन्नपुंसक नपुंसकयोरेव वृत्तिता। इदानीम् अस्य अर्थस्य कथं संगतिः? यतोहि यदा त्रिशब्दः अंगस्य वाच्यवाचक भाव संबंधेन स्त्रियां विद्यमानं यदंगम त्रिशब्द रूपम अंगम तस्य स्थाने तिस्रादेशः स्त्रियां विद्यमानं यदंगम चतुरशब्द रूपम अंगम तस्य स्थाने चतस्रादेशः इति भवति खलु। तदा त्रिशब्दस्य पुन्नपुंसक वृत्तिता एव इति ग्रन्थस्य कथं संगतिः? यतोहि यदा जहत्स्वार्था वृत्तिः अंगीकृता तदा तु जहत्स्वार्थायां वृत्तिपक्षे क्वचिदपि वृत्तिघटक त्रिशब्दस्य अर्थवत्वमेव न भविष्यति। तदा जहत्स्वार्था वृत्तिपक्षे त्रिशब्दः अनर्थकः वर्तते तर्हि कस्मिंश्चिदपि अर्थे त्रिशब्दस्य शक्तिः नास्ति। तर्हि पुंसि अर्थे नपुंसक अर्थे वृत्तिता वाच्यवाचक भाव संबंधेन कथं भवेत् इति प्रश्नः। तस्य समाधानं भट्टोजी दीक्षितः वदति यत् भूतपूर्वगत्या तस्य अयम् आशयः। समासः क्रमेण भवति। समासः क्रमेण इत्युक्ते पूर्वं लौकिक विग्रहवाक्यं प्रदर्श्यते तदनन्तरम् अलौकिक विग्रहवाक्यं तदनन्तरं समासः इति क्रमः वर्तते। तर्हि अलौकिक समासः कुत्र प्रवर्तते? अलौकिक विग्रहवाक्ये एव। अलौकिक विग्रहवाक्यं किमर्थं स्वीक्रियते? लौकिक विग्रहवाक्यं मया किम् उक्तं? समासस्य कश्चन क्रमः अस्ति खलु। पूर्वं लौकिक विग्रहवाक्यम् उच्यते तदनन्तरं यदि भवन्तः जानन्ति चेत् अहम् अग्रे गमिष्यामि, न जानन्ति चेत् बोधयिष्यामि। लौकिक विग्रहवाक्यं पूर्वम् उच्यते यथा राजपुरुषः इत्यत्र समासः करणीयश्चेत् राज्ञः पुरुषः इति लौकिक विग्रहवाक्यं। राजन्ङस् पुरुषु इत्यलौकिक विग्रहवाक्यं। तदनन्तरं षष्ठी इति सूत्रेण समासः। समासत्वात् प्रातिपदिक संज्ञा प्रातिपदिकावयवत्वेन सुपो धातु प्रातिपदिकयोः इत्यनेन सुपः लुकि एकदेश विकृतम् अनन्यवत् इति न्यायेन पुनः प्रातिपदिकत्वे सूत्पत्तौ ऋत्व विसर्गे राजपुरुषः इति रूपम्। अयमेव क्रमः वर्तते खलु। एवञ्च सिद्धान्त कौमुद्यां सर्वसमास शेष प्रकरणे विग्रहः द्विविधः लौकिकः अलौकिकश्च। तत्र लोके प्रयोगार्हः परिनिष्ठितः साधुः लौकिकः लोके प्रयोगानर्हः अलौकिकः इत्युक्तं खलु। तर्हि भट्टोजी दीक्षितस्यापि लौकिक विग्रहवाक्यम् अलौकिक विग्रहवाक्यं च अभिप्रेतं वर्तते। तर्हि लौकिक विग्रहवाक्यं किमर्थं स्वीक्रियते? अलौकिक विग्रहवाक्यं किमर्थं स्वीक्रियते? समासः कुत्र प्रवर्तते? अलौकिक विग्रहवाक्यमेव स्वीक्रियताम्। मास्तु इदानीं समासस्तु शास्त्रे क्रियते। लोकस्तु केवलं राजपुरुष इति पदं प्रयुङ्क्ते। हाँ हाँ वदतु। अहं बोधयामि। समासः न भवति तदा तद् वाक्यं भवतु। विग्रहवाक्यम् इति कथम् उच्यते? समासाभावे राजपुरुष इत्यत्र विकल्पेन समासः भवति खलु।
तर्हि यदा समासः न भवति तदा राज्ञः पुरुषः इति वाक्यं भवतु, तस्य विग्रहवाक्यत्वं कथं स्वीक्रियते? वाक्यं भवतु, समासाभावे वाक्यं। यथा रामो गच्छति इति कस्यापि विग्रहवाक्यमस्ति? विग्रहवाक्यं वर्तते? केवलं वाक्यमस्ति। तद्वत् समासाभावे राज्ञः पुरुषः इति वाक्यं भवतु, विग्रहवाक्यम् इति कथम् अङ्गीक्रियते? समासात् पूर्वं तद् घटकपदानां तत्र यत् अर्थः यः अर्थः अस्ति अहं क्रम बोधयामि। परीक्षार्थम् अहं न पृच्छामि, केवलं भवतां ज्ञानं भवतु इति धिया अहं बोधयामि। यदि अलौकिक विग्रहवाक्यं न स्यात् तर्हि समास विधायक शास्त्राणां प्रवृत्तिः न स्यात्। कुतः? एवं अनुमन्यताम्। इदानीं सिद्धवत् कृत्वा राज्ञः पुरुषः इति लौकिक विग्रहवाक्यं स्वीक्रियते, अलौकिक विग्रहवाक्यं न स्वीक्रियते। तथा सति षष्ठी इति सूत्रस्य प्रवृत्तिः न स्यात्। कथं? षष्ठी इति सूत्रस्य कः अर्थः? षष्ठ्यन्ताभिन्नं समर्थ सुबन्तं सुबन्तेन सह समस्यते, स वा समस्यते सः तत्पुरुषः। एवं खलु? तर्हि राज्ञः पुरुषः अत्र षष्ठी इति सूत्रस्य प्रवृत्तिः न स्यात्। कुतः? तर्हि सूत्रस्य कुत्र प्रवृत्तिर्भवति? यदा सूत्रस्य यद् उद्देश्यं तस्य उद्देश्यस्य यत्र ज्ञानं भवति तत्र शास्त्राणां प्रवृत्तिः। शास्त्राणां कुत्र प्रवृत्तिः? यत्र तस्य उद्देश्यं भवति तत्रैव शास्त्राणां प्रवृत्तिः। यत्र उद्देश्यं न भवति शास्त्रस्य तत्र शास्त्राणां न प्रवृत्तिः। शुद्ध्युपास्यः इत्यत्र आद्गुणः इति शास्त्रं कुतो न प्रवर्तते? यतोहि आद्गुणः इति शास्त्रस्य यद् उद्देश्यं वर्तते अवर्णावधिक परत्व विशिष्ट अस्त्वं तादृश उद्देश्यं शुद्धि उपास्य इत्यत्र नास्ति इति कृत्वा आद्गुणः इति शास्त्रं शुद्धि उपास्य इत्यत्र न प्रवर्तते। एतेन किं सिद्धं? शास्त्राणां स्वीयोद्देश्यतावच्छेदकावच्छिन्ने प्रवृत्तिः। शास्त्राणां स्वीय उद्देश्यतावच्छेदकावच्छिन्ने प्रवृत्तिः। आद्गुणः इति शास्त्रस्य यदुद्देश्यम् अवर्णावधिक परत्व विशिष्ट अचि अच् उद्देश्यं वर्तते। उद्देश्यतावच्छेदकं किमस्ति? अचि वृत्ति धर्मः। यदि कदापि कस्यचित् धर्मं पृच्छामि तदा तत्र त्व प्रत्ययं योजयित्वा धर्मः तस्य वक्तव्यं। तर्हि उद्देश्यता कुत्र अस्ति? अवर्णावधिक परत्व विशिष्ट अचि अथवा अजव्यवहित पूर्वत्व विशिष्ट अवर्णे, उभयथापि वक्तुं शक्यते। तर्हि आद्गुणः इति शास्त्रीय उद्देश्यतावच्छेदकं किम्? उद्देश्यतावच्छेदकं किं? तादृश अस्त्वं वक्तव्यम्। अवर्णावधिक परत्व विशिष्ट अस्त्वं तदवच्छिन्नः कः भवति? अवर्णावधिक परत्व विशिष्ट अच्। तर्हि यत्र अवर्णावधिक परत्व विशिष्ट अज् भवति तत्र आद्गुणः इति शास्त्रं प्रवर्तते। एवं खलु? तर्हि शास्त्राणां स्वीय उद्देश्यता वच्छेदका वच्छिन्ने प्रवृत्तिः। अत्र षष्ठी इति सूत्रस्य उद्देश्यं किमस्ति? षष्ठ्यन्तम् उद्देश्यं वर्तते। तर्हि उद्देश्यतावच्छेदकं षष्ठ्यन्तत्वं। पुनः उद्देश्यं किमस्ति? सुबन्तं। तर्हि उद्देश्यतावच्छेदकं सुबन्तत्वं। तर्हि यत्र द्वे उद्देश्ये स्तः तत्र उद्देश्यतावच्छेदकं द्वयं भविष्यति, षष्ठ्यन्तत्वम् अथ च सुबन्तत्वम्। षष्ठ्यन्त इत्यस्य कः अर्थः? इत्युक्ते इदानीं परिष्कारः मास्तु, आदौ एव मया उक्तं खलु परिष्कारं न वदिष्यामि। षष्ठ्यन्त इत्यस्य कः अर्थः? यदा अत्र नान्त इत्यस्य कः अर्थः? अत्र नकारः लिखितः अस्ति। नान्त इत्यस्य कः अर्थः?
नकारः अन्ते यस्य सः नान्तः। तर्हि यस्य समुदायस्य अन्ते नकारः भवति सः समुदायः नान्त इति कथ्यते। तर्हि षष्ठ्यन्त इत्यस्य कः अर्थः? षष्ठी अन्ते यस्य सः तत्पदं षष्ठ्यन्तम्। राज्ञः इत्यत्र अन्ते कः अस्ति? हा? षष्ठी वर्तते, विसर्गः अस्ति। राज्ञः इत्यत्र अन्ते कः अस्ति? विसर्गः वर्तते, षष्ठी न वर्तते। अथवा यदि कथंचित् द्वयोः समुदायः समुदायं गृहीत्वा अन्ते, तर्हि अत्र अह इति अन्ते वर्तते। अह राज्ञः इत्यत्र जकारोत्तरवर्ती अकारः एवञ्च विसर्गः। तर्हि अन्ते कः अस्ति? अह इति अन्ते वर्तते। अह इत्यस्य षष्ठी संज्ञकत्वं न वर्तते, यतोहि षष्ठी नाम का? तर्हि स्वादिपान्त समुदाय घटक नस् ओस् आम् इत्येतत् तृतीयान्यतमत्वम्। षष्ठी इत्युक्ते स्वादिपान्त समुदाय घटक। स्वादिपान्त समुदाय सु इत्यतः आरभ्य सु पर्यन्तं स्वादिपान्त समुदाय। तद घटकः यः नस् ओस् आम् इति तृतीयं, तदन्यतमत्वं षष्ठी संज्ञकत्वम् अस्ति खलु। तर्हि त्रिषु मध्ये अह इत्यस्य पाठः अस्ति। तर्हि अह इति षष्ठी संज्ञकः न वर्तते। तस्मात् षष्ठ्यन्तं पदं राज्ञः इति पदं नास्ति। अतः षष्ठी इति सूत्रस्य प्राप्तिः न स्यात्, उद्देश्यतावच्छेदक ज्ञानाभावात्। यदि अलौकिक विग्रह वाक्यं स्वीक्रियते तर्हि अलौकिक विग्रह वाक्यं किं भवति? राजन् ङस्। तत्र अनुबंध लोपः अपि न क्रियते। इदमपि एकं वैशिष्ट्यं पश्यन्तु। यदा अलौकिक विग्रह वाक्यं क्रियते तदा अनुबंध लोपः अपि नास्ति। राजन् ङस् पुरुष सु एवं नास्ति राजन् अस्। कदाचित् एवं विग्रहः दृष्टः। राजन् अस् पुरुष सु सर्वत्र अनुबंध विनिर्मुक्त पदार्थोपस्थितिर्भवति नव्यानान्येपि, किन्तु विग्रह वाक्ये अनुबंध विनिर्मुक्त पदार्थोपस्थिति न। कुतः? अनुबंध विनिर्मुक्त पदार्थोपस्थिति यदि अंगीक्रियेत तर्हि षष्ठी संज्ञक प्रत्ययेषु मध्ये अनुबंध विनिर्मुक्तः न पठितः वर्तते, तदा पुनः षष्ठ्यन्तत्व ज्ञानं न स्यात्। अतः विग्रह अलौकिक विग्रह वाक्ये नव्यानान्येपि अनुबंध विनिर्मुक्त पदार्थोपस्थितिः न स्वीक्रियते। तर्हि राजन् ङस् पुरुष सु, अत्र ङस् प्रत्ययः षष्ठी संज्ञकः अस्ति न वा? सः अन्ते वर्तते न वा? अतः षष्ठ्यन्तं भवति। राजन् ङस् इति षष्ठ्यन्तं वर्तते। पुरुषसु अत्र सुप्रत्ययः अन्ते अस्ति न वा? तदन्तं भवति पुरुषसु, तर्हि तत् सुबन्तं भवति। तर्हि उद्देश्यतावच्छेदक ज्ञान संपादनाय अलौकिक विग्रह वाक्यं स्वीक्रियते। तर्हि अलौकिक विग्रह वाक्यमेव भवतु। किमर्थं लौकिक विग्रह वाक्यं स्वीक्रियते? तर्हि समस्तस्य पदस्य शक्तिग्रहार्थम् अलौकिक विग्रह वाक्य लौकिक विग्रह वाक्यं समस्तस्य पदस्य शक्तिग्रहार्थम् अलौकिक विग्रह वाक्य। यतोहि विग्रहः कः? वृत्त्यर्थावबोधकं वाक्यं विग्रहः। वृत्त्यर्थावबोधकं वाक्यं विग्रहः। भवान् यदा गृहे अभ्यासं करोति तदा उच्चैः शब्दं कृत्वा अभ्यासं करोतु। एवं न कदाचित् शब्दं कृत्वा अभ्यासं करोति न करोति। इतः परं शब्दं कृत्वा भवान् अभ्यासं करोतु। एवं खलु? तदा अंतःकरणे संस्कारः भवति। स्वेन उच्चरितस्यापि शब्दस्य स्वश्रोत्रेन्द्रियेण श्रावण प्रत्यक्षं जायते। अहं शब्दं करोमि तर्हि स्वकीयम् उच्चरितं शब्दं स्वयं न शृणोमि, शृणोम्येव। अतः शब्दं कृत्वा अभ्यासः करणीयः। तर्हि लौकिक विग्रह वाक्यं किमर्थं? वृत्त्यर्थावबोधकं वाक्यं विग्रहः। तर्हि
वृत्तस्य समासस्य कस्मिन् अर्थे शक्तिः वर्तते इति ज्ञानाय लौकिक विग्रहवाक्यं स्वीक्रियते। लौकिक विग्रहवाक्यं यदि न स्यात् तर्हि समस्तस्य पदस्य कुत्र शक्तिः इति ज्ञानं न भवेत्। अतः लौकिक विग्रहवाक्यं स्वीक्रियते। अन्यथा क्वचित् समासे विभिन्नानि रूपाणि भवति, विभिन्नानि रूपाणि भवन्ति। युवजानिहि, युवतिः जाया यस्य असौ युवजानिहि, तर्हि वृत्तं पदं वर्तते युवजानिहि। जानिपदस्य कः अर्थः यदि न ज्ञायेत तदा सति जानिपदस्य वस्तुतः अर्थः नास्ति, यतोहि जायायाः निङ् इति सूत्रेण निङादेशः। तर्हि युवजानि इति वृत्तस्य कुत्र शक्तिः इति शक्तिग्रहः न स्यात्। यदा लौकिक विग्रहवाक्यम् उच्यते युवतिः जाया यस्य, तदा युवजानि इति वृत्तस्य समाससंज्ञकस्य पदस्य शक्तिग्रहः आञ्जस्येन भवति। तर्हि लौकिक विग्रहवाक्यं किमर्थम् अङ्गीक्रियते? शक्तिग्रहार्थं। वृत्त्यर्थावबोधकतया लौकिक विग्रहवाक्यं, समासशास्त्रस्य प्रवृत्त्यर्थं च अलौकिक विग्रहवाक्यं स्वीक्रियते। अलौकिक विग्रहवाक्यं स्वीक्रियते। कक्षायाम् उपविश्य मोबाइल यंत्रं न चालनीयम्, एवं खलु? न कक्षायाम् अपि तु गृहेपि अध्ययनकाले मोबाइल यंत्रं न चालनीयम्। एकदा अहं सभायां गतवान् आसम् धारवाड़ मध्ये। तदा श्री हरिधाय गुडे गुरुचरणाः समागताः आसन्। तर्हि इदानीं छात्राणां तथा व्युत्पत्तिः न वर्धते, तत्र किं कारणं? तर्हि गुरुचरणैः एवम् उक्तं यत् मोबाइल यन्त्रं कारणम्। इदानीं मोबाइल यन्त्रमस्ति खलु, अतः पूर्वापेक्षया इदानीन्तनाः छात्राः बुद्धिमन्तः, तथापि व्युत्पत्तिः कथं न वर्धते? तत् मोबाइल यन्त्रमस्ति कारणम्। यतोहि एक घण्टाद्वयं वा यावत् अध्ययनं भवति, तर्हि मध्ये नूनं वाट्सप् स्टेटस् अन्यत् यत्किमपि किमपि भवति तत्सर्वं नूनं न केवलं छात्राः अपि विद्वांसः अपि पश्यन्त्येव। तेन एकाग्रता न भवति। एकाग्रतायाः अभावे विषयस्य सम्यक्तया अवबोधः अथवा अवबुद्धस्य अर्थस्य दार्ढ्यं न भवति। तेन इदानीं व्युत्पत्तिः न वर्धते। अतः यन्त्रस्य प्रयोगः मास्तु, न्यूनात् यद् आवश्यकं तावत् एव यन्त्रस्य प्रयोगः, अन्यथा यन्त्रस्य प्रयोगः न करणीयः। यन्त्रस्य कः उपयोगः? यत् गुरवः आगत्य कक्षायां पाठयन्ति चेत् रिकार्डिङ्ग् भवतु। यदि कालान्तरे श्रूयते चेत् भवतां संस्कारस्य उद्बोधः स्यात्, व्युत्पत्तेः वर्धनं स्यात्। अनावश्यकं वाट्सएप्, फेसबुक, अन्यत् किं भवति? किं न श्रूयते? यूट्यूब, इंस्टाग्राम, अस्तु। तर्हि एतत् सर्वम् अनावश्यकतया न द्रष्टव्यं, तेन समयस्य हानिः भवति। यदा ग्रन्थानाम् अध्ययनं भवति, पश्चात् भवन्तः विद्वांसः भविष्यन्ति, प्रोफेसर् पदे नियुक्ताः, तदानीं तु पुनः अध्ययनस्य कालः, अवसरः न लप्स्यते। तदानीं तु अनिच्छनपि तत् लैपटॉप उद्घाट्य तत् कार्यं करणीयं भवत्येव। यदा क्वचित् नियुक्तिः भवति तदा इच्छा न वर्तते। यदि रिपोर्ट सबमिट करणीयमस्ति चेत् किं करणीयम्? उपविश्य, अनिच्छनपि उपविश्य तत् सर्वं टाइप, अन्यत् सर्वं तत्र किं भवति, टाइप भवति, अन्यत् पीपीटी, टाइप भवति, पीपीटी, पुनः उच्चैः वदन्तु। एक्सेल, सम्यक् सम्यक्, एक्सेल इत्यादिकं सर्वं निर्मातव्यं भवत्येव। अतः यदा उद्योगस्य प्राप्तिः भविष्यति तदानीम् अस्य अवसरः न लप्स्यते। यन्त्रदर्शनस्य, लैपटॉप चालनस्य महान् अवसरः लप्स्यते। तस्मात् इदानीं मास्तु।
यस्मिन् काले यत् कार्यं करणीयं तस्मिन् काले यदि क्रियते चेत् वरं भवति, अन्यथा तत् वरं न भवति। अतः यन्त्रस्य न्यूनातिन्यूनं प्रयोगः भवतु, अधिकतया प्रयोगः न भवतु इति प्रार्थना अस्ति मम। भर्त्सनं तर्जनं वा न वर्तते, अहं भवतः सर्वान् प्रार्थयामि। तर्हि अत्र अत्र लौकिक विग्रहवाक्यस्य अलौकिक विग्रहवाक्यस्य च आवश्यकता दर्शिता खलु। एतदनन्तरम् अत्र जहत् स्वार्थावृत्तिः एव अङ्गीकृता। जहत् स्वार्थावृत्तिपक्षे त्रिशब्दस्य कथं पुन्नपुंसकयोरेव वृत्तिता। तर्हि भूतपूर्वगत्याश्रयणेन, भूतपूर्वगतिः इत्यस्य अयमाशयः, समासात् पूर्वं लौकिक विग्रहवाक्यं प्रदर्श्यते खलु। तर्हि लौकिक विग्रहवाक्ये व्यपेक्षारूपस्य सामर्थ्यस्य सत्त्वेन राज्ञः अर्थवत्वं वर्तते न वा, पुरुषस्य अर्थवत्वम् अस्ति न वा, तद्वदेव प्रियाः त्रयः यस्य इति वाक्यघटक त्रिशब्दस्यापि पुंसी वृत्तिता अस्ति न वा। अतः संप्रतिका जहत् स्वार्थावृत्तिपक्षे संप्रतिका भावेपि भूतपूर्वगतिः आश्रीयते इति न्यायेन भूतपूर्व पुं वाचकत्वमादाय समास घटक त्रिशब्दस्य पुंसी वृत्तिता स्वीकरणीया। समास घटक त्रिशब्दस्य क्लीबे वृत्तिता अंगीकरणीया। तस्मात् त्रिशब्दस्य पुन्नपुंसकयोः वृत्तिता संगच्छते एव। तर्हि जहत्स्वार्थावृत्ते भवति यत्र रूढार्थेन विरोधः भवति। तर्हि समुदायार्थस्य समुदायार्थेन साकं यत्र अव्यवार्थस्य विरोधः तत्रैव जहत् स्वार्थः। तर्हि जहत् तर्हि इदं वचनं तु तर्हि अत्र जहत् स्वार्थः स्वीकर्तुं न शक्यते। तस्मात् जहत् स्वार्थः इत्यस्य कः आशयः? जहत् स्वार्थः इत्यस्य आशयः यत् पदं स्वार्थं जहाति। पदं स्वार्थं जहाति इत्युक्ते सर्वांशम् अर्थं न जहाति। अन्यथा जहत् स्वार्थायां वृत्तिपक्षे कार्यकालपक्षे राजन शब्दस्य प्रातिपदिक संज्ञा न स्यात्। यतोहि जहत् स्वार्थावृत्तिपक्षे राजन शब्दस्य कश्चन अर्थः न वर्तते। अतः वृत्तिमत्वरूप अर्थवत्वाभावात् राजन शब्दस्य प्रातिपदिक संज्ञा न स्यात्। तर्हि प्रातिपदिक संज्ञायाः अभावे न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपः न स्यात्। एवं खलु। तस्मात् जहत् स्वार्थः इत्यस्य कः अर्थः? जहति पदानि स्वार्थम् इति तु विग्रहः वर्तते, किन्तु जहत् स्वार्थावृत्तिपक्षे पदम् अस्माकं गुरुचरणाः एवं वदन्तः आसन्। जहत् स्वार्थावृत्तिपक्षे पदं सर्वांशं स्वार्थं न जहाति, अपितु जहत् स्वार्थावृत्तिपक्षेपि पश्यन्तु, राजपुरुष इत्यत्र जहत् स्वार्थावृत्तिः अस्ति खलु। जहत् स्वार्थावृत्तिपक्षेपि राजपुरुष इति समास संज्ञक शब्देन कः अर्थः बोधः? कस्य अर्थस्य बोधः? राजनिष्ठ प्रकारता निरूपित विशेष्यतावान् पुरुषः इत्यर्थस्य बोधः भवति खलु। तर्हि अयम् अर्थः राजपुरुष इति समास संज्ञकेन अर्थेन बुद्धः। जहत् स्वार्थावृत्तिपक्षे राजपदेन कस्य अर्थस्य त्यागः कृतः? तर्हि उच्यते यत् राजशब्दस्य अंशद्वयं वर्तते, प्रकारतांसः विशेष्यतांसः। राजशब्दस्य राजत्व विशिष्ट राज अर्थे शक्तिः। तर्हि राजत्वे प्रकारता वर्तते, राज्ञी विशेष्यता वर्तते। पुरुष शब्दस्यापि पुरुषत्व विशिष्ट पुरुषे शक्तिः। तर्हि पुरुष पदं पुरुष पदस्यापि अंशद्वयं वर्तते, प्रकारतांसः विशेष्यतांसः। यदा समासवृत्तिः जाता तदा राजपदं विशेष्यतांसस्य त्यागं कृतवत्।
पुरुषपदं प्रकारतांसस्य त्यागं कृतवत् एवञ्च ता प्रकारतांसस्य त्यागमात्रेण विशेष्यतांसस्य त्यागमात्रेण जहत्स्वार्था वृत्ति व्यवहारः भवति। एवञ्च यत्र जहत्स्वार्था तत्र अजहत्स्वार्थापि वर्तते, यत्र अजहत्स्वार्था तत्र जहत्स्वार्थापि वर्तते। अतएव अग्रे दीक्षितः जहत्स्वार्था जहत्स्वार्थे द्वे वृत्तिस्ते पुनस्त्रिधे भेद संसर्ग उभयम् इति वाच्य व्यवस्थिते इति उक्तं खलु। तर्हि सर्वत्र यत्र जहत्स्वार्था वृत्तिः तत्र अजहत्स्वार्थापि वृत्तिः वर्तते, यत्र अजहत्स्वार्था वृत्तिः तत्र जहत्स्वार्थापि वृत्तिः वर्तते। कम अंशम् आदाय प्रकारतांसं विशेष्यतांसम् आदाय अत्र अजहत्स्वार्था वृत्तिपक्षे राजपदं प्रकारतांसस्य त्यागं न कृतवत्, पुरुषपदं विशेष्यतांसस्य त्यागं न कृतवत् इति कृत्वा अजहत्स्वार्था जहत्स्वार्थापि कथमस्ति, राजपदं विशेष्यतांसस्य त्यागं कृतवद् वर्तते, पुरुषपदं प्रकारतांसस्य त्यागं कृतवद् वर्तते इति कृत्वा जहत्स्वार्था वृत्तिपक्षः। यथा भिक्षुकः भिक्षां याचमानः पूर्वेद्युः प्राप्तां भिक्षां न अपरेद्युः जहाति न गृहीत। कश्चन भिक्षु भाष्यकारः समर्थ पदविति इति सूत्र भाष्ये भवति, समर्थ पदविति इति सूत्र भाष्ये वदति भिक्षुकोऽयं न पूर्वां भिक्षां जहाति। तस्य भाष्यस्य अयम् आशयः। कश्चन भिक्षुकः वर्तते, भिक्षुकः इत्युक्ते कदाचित् भिक्षां याचते खलु, स अद्य 100 रूप्यकाणि प्राप्तवान्। तर्हि अग्रिमदिने अद्य 100 रूप्यकाणि प्राप्तवान्, तेषु 50 रूप्यकाणि व्ययीकृतवान्, 50 रूप्यकाणि अवशिष्टानि वर्तन्ते। तर्हि श्वः यदि भिक्षां याचयिष्यते तदा तस्य अवशिष्टस्य 50 द्रव्यात्मकस्य रूप्यकस्य परित्यागं करिष्यति, करोति वा? न अवगतवान्? न करोति। तर्हि भिक्षुकः भिक्षां याचमानः पूर्वेद्युः प्राप्तां भिक्षां अपरेद्युः न जहाति। अतः न जहाति चेत् जहत्स्वार्था वृत्तिपक्षेपि कंचन अंशं जहाति किन्तु कंचन अंशं न जहाति। तद्वदेव राजपदं विशेष्यतांसं जहाति प्रकारतांसं न जहाति। अत्र जहत्स्वार्था तु तत्रैव रूढिर्यत्र विरोधनी। यदि अस्य नियमस्य संचारः करणीयश्चेत् समुदायार्थेन साकम् अव्यवार्थस्य विरोधः अस्ति। यतोहि समुदायार्थे विशेष्य विशेषण प्रकार विशेष्ययोः व्यत्यासः दृश्यते, अव्यवार्थे तु प्रकार विशेष्ययोः व्यत्यासः न दृश्यते। अव्यवार्थः कः? प्रियत्वनिष्ठ प्रकारता निरूपित प्रियनिष्ठ विशेष्यता, त्रित्वनिष्ठ त्रित्व संख्यानिष्ठ प्रकारता निरूपित संख्येयनिष्ठ विशेष्यता। तत्र समुदायार्थः कः? त्रित्वनिष्ठ संख्यानिष्ठ प्रकारता निरूपित विशेष्यतावत् प्रियनिष्ठ प्रकारता निरूपित अन्य पदार्थनिष्ठ विशेष्यता इति समुदायार्थः वर्तते। चेत् समुदायार्थेन साकम् अव्यवार्थस्य विरोधः अत्रापि अस्ति। तस्मात् जहत्स्वार्था तु तत्रैव रूढिर्यत्र विरोधनी इति दीक्षितनये प्रियत्रि इत्यत्र जहत्स्वार्था वृत्तिस्वीकार पक्षेपि नियमेन साकं विरोधः आपादयितुं न शक्यते। अवगतम्? इदानीम् अन्तिमपक्षे केवलं नाम यत्र अन्यपदार्थनिष्ठ विशेष्यता अस्ति तन्निरूपिता विशेषणता केवलं प्रियनिष्ठा अस्ति। किम् अन्यपदार्थनिष्ठ यदा विशेष्यता स्वीक्रियते अन्तिमपक्षे तदानीं विशेषणता केवलं प्रियनिष्ठा उच्येत वा? प्रियनिष्ठा एव अस्ति। प्रियनिष्ठा विशेषणतापि वर्तते, विशेष्यतापि अस्ति। यतोहि त्रित्वनिष्ठ प्रकारता निरूपित विशेष्यतापि
प्रिय शब्दे वर्तते, अन्य पदार्थनिष्ठ विशेष्यता निरूपित प्रकारतापि प्रिय शब्दे वर्तते। तर्हि प्रिय शब्दे प्रकारतापि अस्ति, विशेष्यतापि वर्तते। प्रियशब्देव विशेषणता नाम प्रकारता उच्यते। प्रकारता अस्ति खलु? तर्हि प्रकारः तु नाम प्रियत्रि इति सम्पूर्णः अपि नाम न अंशः स एव प्रकारः भवति। सत्यम्, अंशः इदानीम् अन्य पदार्थ प्रधानः अस्ति खलु, तर्हि अन्य पदार्थे विशेष्यता अन्य पदार्थः बहुव्रीहेः अर्थः एवं खलु। तर्हि प्रियत्रि इत्यस्य अर्थः अन्य पदार्थः स्त्रीरूपः अर्थः। तर्हि स्त्रीरूप अर्थनिष्ठ विशेष्यता निरूपित प्रकारता प्रिय शब्दे अस्ति न वा? यतोहि त्रिशब्देन किन्निष्ठातृत्व संख्या बोध्यते, स्त्रीनिष्ठातृत्व संख्या बोध्यते, प्रिय पदार्थनिष्ठतृत्व संख्या। तर्हि तृत्व संख्यानिष्ठ प्रकारता निरूपित विशेष्यता कुत्र अस्ति? एवंच प्रिय पदार्थः अन्य पदार्थे विशेषणं वर्तते न वा? अस्ति खलु। तर्हि त्रित्व विशिष्ट प्रिय पदार्थनिष्ठ प्रकारता निरूपित विशेष्यता अन्य पदार्थनिष्ठा इति कृत्वा अन्य पदार्थ प्रधानो बहुव्रीहि एवं खलु। तर्हि अत्र प्रिय शब्दे प्रकारतापि आगता, प्रिय शब्दे विशेष्यतापि आगता। अवगतं न? तस्य बोधः न जातः। बोधः जातः, परन्तु तदेव तत् सम्बन्धमेव किञ्चित् चिन्तयामि। न इदानीं नाम द्वयोः पदार्थयोः यदा समासः क्रियते, हा एकपदार्थनिष्ठप्रकारतायाः एव निरूपितत्वं किमर्थम् अन्यस्मिन् पदार्थे स्वीक्रियते? कुत्र? नाम यदा द्वयोः पदयोः समासं कृत्वा एव अन्यपदार्थबोधकत्वं स्वीक्रियते, हा तदानीम् अन्यपदार्थनिष्ठ विशेष्यतायाः निरूपितप्रकारता केवलं एकस्मिन् पदे किमर्थं स्वीक्रियते इति। यतोहि समास वृत्तेः प्राक् पूर्वोत्तर पदार्थयोः समानाधिकरण्यम् अपेक्षते। एतदर्थं समासः कदा क्रियते? अलौकिक विग्रहवाक्ये। तर्हि प्रियजस् त्रिजस् इत्यवस्थायामेव अनेकमन्य पदार्थे इति सूत्रेण समासः क्रियते खलु। समासात् पूर्वं प्रियजस् पदार्थयोः कः संसर्गः? अभेद संसर्गः एवं खलु। तर्हि समासात् पूर्वं प्रिय पदार्थे अभेद संबंधेन त्रित्ववत् पदार्थः भासते न वा प्रकारतया? तर्हि वृत्तौ अपि सह एव अर्थः प्रकारतया भासेत खलु। सामानाधिकरण्यं न स्यात् तर्हि समासः न भवेत्। यत्र समान विभक्त्यन्तस्थले समानाधिकरण्य सत्वेव समासः, व्यधिकरण बहुव्रीहि यत्र भवति तत्र तु उभयोः अभेद संबंधेन विशेष्य विशेषण भावः नास्ति इति वक्तुं शक्यते। किन्तु यत्र प्रथमान्तानां बहुव्रीहि समासः तत्र पूर्वोत्तर पदार्थयोः अभेद संबंधेन अन्वयस्तु इष्यते एव। अभेद संबंधेन अन्वयः नास्ति चेत् समासः न भवति। घटः पटः यस्य भवति समासः, घटः पटः यस्य उभयोः प्रथमान्तता वर्तते। अत्र बहुव्रीहि समासः कुतो न भवति? घटपट पदार्थयोः अभेद संबंधेन अन्वयस्य बाधितत्वात् एवं खलु। तर्हि यत्र अभेद संबंधेन विशेष्य विशेषण भावः प्रथमान्तता च तत्रैव बहुव्रीहि समासः। चित्रागावो यस्य चित्रगो पदार्थयोः अभेद संबंधेन विशेष्य विशेषण भावः वृत्तिवाक्यात् अलौकिक विग्रह वाक्यात् अवगाहते, अतः तादृश स्थले समासः। घटः पटः यस्य घटसु पटसु इत्यवस्थायां घटपट पदार्थयोः अभेद संबंधेन विशेष्य विशेषण भावः न शाब्दः, तस्मात् न तत्र समासः। अवगतवान्? अतएव प्रिय पदार्थे एव प्रकारता अन्य पदार्थनिष्ठ विशेष्यता निरूपिता, त्रित्वनिष्ठ प्रकारता निरूपित विशेष्यता च अंगीक्रियते। अवगतवान्? चलन्तु अग्रे। त्रिशब्दस्य पुनपुंसकवाचितातो भूतपूर्वगत्या उत्तरपदार्थ प्रधानस्तत्पुरुषः इत्यादि सिद्धांत प्रवादस्य एवमेव निर्वाह्यत्वात् जहत्स्वार्थ वृत्ति पक्षे प्राचीनैः आचार्यैः प्रायेण पूर्व पदार्थ प्रधानो अव्ययी भावः, प्रायेण उत्तर पदार्थ प्रधानस्तत्पुरुषः,
प्रायेण उभय पदार्थ प्रधानो द्वंद्वः प्रायेण अन्य पदार्थ प्रधानः बहुव्रीहि इति यल्लक्षणमुक्तं बाहुल्याभिप्रायेण यल्लक्षणं स्वाभाविकं लक्षणं कृतं वर्तते तदपि लक्षणं भूतपूर्व गतिम् आश्रित्यैव संघटनीयम् यतोहि जहत्स्वार्थावृत्ति पक्षे न पूर्वपदस्य अर्थः वर्तते न वा उत्तरपदस्य अर्थः समुदायस्यैव अर्थः वर्तते सोऽपि अर्थः अखण्डः न सखण्डः यदि समुदायेन अर्थः उपस्थाप्यते तदा तस्मिन् अर्थे न कोऽपि प्रकारतया भासते न कोऽपि विशेष्यतया भासते अपितु सः अर्थः अखण्डः वैयाकरणानान्वये राजपुरुष इति शब्देन कः अर्थः भवति इदानीं लिखित्वा मनसि स्थापनीयं स्वस्वामी भाव संबंधेन राजविशिष्टः पुरुषः अयमेव वाक्यार्थबोधः न तु राजनिष्ठ प्रकारता निरूपित विशेष्यतावान् पुरुषः इति समुदाय शक्त्या अयम् अर्थबोधः न भवति जहत्स्वार्थावृत्ति पक्षे जहत्स्वार्थावृत्ति पक्षे न तु राजपदार्थः वर्तते न तु पुरुष पदार्थः वर्तते अपितु स्वस्वामी भाव संबंधेन राजविशिष्टः पुरुषः यः अखण्डार्थः तन्निरूपित शक्ति समुदाये वर्तते राजपुरुष इति शब्दे अतः तत्र प्रकार विशेष्य भावेन अन्वयबोधः न भवति तस्मात् जहत्स्वार्थावृत्ति पक्षे राजपुरुष इति शब्देन यह वाक्यार्थबोधः वैयाकरणानान्वये स्वस्वामी भाव संबंधेन राजविशिष्टः पुरुषः सः अखण्डः वाक्यार्थबोधः तस्य पदार्थता विशिष्टस्य वर्तते एकदेशस्य पदार्थता नास्ति अतएव रिद्धादि पदार्थानां न तत्र अन्वयः पदार्थः पदार्थेन अन्वयति न तु पदार्थैकदेशेन इति व्युत्पत्ति विरोधः अवगतवान् चलन्तु अग्रे एवं प्रियति सा पुमान् इत्यत्र स्त्रियां वृत्तिरपि भूतपूर्वगत्यैव हाँ एवं प्रियतिसा पुमान् एवं इत्युक्ते यथा प्रियत्रि शब्दे त्रिशब्दस्य भूतपूर्व गतिमाश्रित्य पुंसि वृत्तिता क्लीवे वृत्तिता च अंगीकृता एवमेव प्रियतिसा पुमान् प्रियाः तिस्रः यस्य पुंसः प्रियाः तिस्रः यस्य पुंसः सः प्रियतिसा पुमान् इति प्रियतिसा इति प्रथमा एकवचनस्य रूपम् अत्रापि त्रिशब्दस्य पुंसि वृत्तिता स्त्रीत्वेवा वृत्तिता भूतपूर्व गतिम् आश्रित्य वर्तते अजहत्स्वार्थापक्षे तु स्त्रीनिष्ठ संख्या समर्पकयोः स्त्रीचतुरोः इति विवक्षितोऽर्थः यदा अजहत्स्वार्थावृत्ति पक्षः अंगीक्रियते तदा अजहत्स्वार्थावृत्ति पक्षे त्रिचतुरोः स्त्रियां तिस्त्रिचतस्री इत्यस्य कः अर्थः स्त्रीनिष्ठ संख्या समर्पक त्रिशब्दस्य स्थाने तिस्रादेशः स्यात् अजादि विभक्तौ स्त्रीनिष्ठ संख्या समर्पक चतुर्शब्दस्य स्थाने चतस्रादेशः स्यात् अजादि विभक्तौ परतः इति विवक्षितो अर्थः शब्द मर्यादया अयम अर्थः न लभ्यते विवक्षितः अर्थः इति कमर्थम् उच्यते स्त्रीनिष्ठ संख्या प्रतिपादकयोः त्रिचतुरोः क्रमेण तिस्त्रिचतस्री आदेशः इति विवक्षितः अर्थः इति कथम् उच्यते अयं शाब्दः अर्थः नास्ति शाब्दः अर्थः विवक्षितः अर्थः इत्यनयोर्मध्ये भेदः अवगम्यते शाब्दः अर्थः विवक्षितः अर्थः अनयोर्मध्ये भेदः अवगम्यते